अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्ढवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तथा गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयम् मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारभथास्तदा यत् कदापि रामेण समं वनान्ते वनश्रियं वीक्ष्य चरन् सुखेन श्रीरामनाम्नः स्वसखस्य वाचा मोदादगाथेनुककाननं त्वम् उत्तालतालीनिवहे त्वदुक्त्या बलेन धूतेऽथ बलेन दोर्भ्याम् मृदुःखरश्चाप्यपतत् पुरस्तात् फलोत्करोधेनुकदानवोऽपि समुद्यतो धैनुकपालनेऽहं कथं वधं धैनुकमद्य कुर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौखयोधारमजीघतस्त्वम् तदीयभृत्यानपि जम्बुकत्वेनोपागतानग्रज संयुधस्त्वम् जम्बूफलानीव तदा निरास्तः तालेषु खेलन् भगवन्निरास्तः विनिघ्नति त्वय्यत जम्बुकौखम् स नामकत्वाद्वरुणस्तदानीम् भयाकुलो जम्बुकनामधेयम् श्रुतिप्रसिद्धं व्यथितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमद्येति सुरैर्नुतस्त्वम् सत्यं फलं जातमिहेतिहासी बालैः समं तालफलान्यभुङ्क्ताः मधुद्रवसृन्दी बृहन्दितानि फलानि मेदोभरभृन्दि भुक्त्वा तृप्तैश्च दृप्तैर्भवनं फलौघं वहद्भिरागा खलु बालकैस्त्वम् हतो हतो धेनुक इत्युपेत्य फलान्यदद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात् सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।